श्री गुरवे नमः सर्वलोकानां विषये भवरोगिणां सर्वविद्यानां दक्षिणामूर्तये नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवस्ववान् भवाय नमः देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतयवनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरधरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा देवाय विद्महे परब्रह्मणे धीमहि सद्गुरुदेवताभ्यो नमः ओम विघ्नपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः ओम हिरण्यलिङ्गाय नमः सुवर्णाय ओम वर्णलिङ्गाय नमः दिव्याय ओम नमः दिव्यलिङ्गाय नमः भवाय ओम नमः भवलिङ्गाय नमः सर्वाय ओम नमः सर्वलिङ्गाय नमः ज्वलाय नमः ओम ज्वललिङ्गाय नमः आत्माय नमः ओम आत्मलिङ्गाय नमः परमाय ओम नमः परमलिङ्गाय नमः सूर्यस्य सर्वलिङ्गगुष्टावयतिपायनं सर्वपवित्रम् ॐ मङ्गलम् ओङ्कारमङ्गलम् ॐ मङ्गलम् ओङ्कारमङ्गलम् ॐ नमः परमात्मगुरवे मङ्गलम् सद्गुरवे मङ्गलम् सद्गुरवे मङ्गलम् नामङ्गलम् नाकारमङ्गलम् नामङ्गलम् नाकारमङ्गलम् नादबिन्दुकलातीत गुरवे मङ्गलम् सद्गुरवे